स्वल्पस्नायुवसावशेषमलिनं निर्मांसमप्यस्थिकं श्वा लब्ध्वा पारितोषमेति न तु तत् तस्य क्षुधः शान्तये सिंहो जम्बुकमङ्कमागतमपि त्यक्त्वा निहन्ति द्वीपं सर्वः कृच्छगतोऽपि वाञ्छति जनः सत्त्वानुरूपं फलम् स्वल्पस्नायुवसावशेषमलिनं निर्मांसम् अपि अस्थिकं श्वा लब्ध्वा पारितोषम् इति न तु तत्तस्य क्षुधः शान्तये सिंहा जम्बुकम् अङ्कम् आगतम् अपि त्यक्त्वा निहन्ति द्वीपं सर्वः कृच्छगतः अपि वाञ्छति जनाः सत्त्वानुरूपं फलम्।